अथा पिण्डाकाशस्थलम् यथा पिण्डस्थ आकाशः यथा पिण्डस्थ आकाशः तथात्मा पूर्ण उच्यते तथात्मा पूर्ण उच्यते एतदर्थविवेको यः एतदर्थ विवेको यः पिण्डाकाशस्थलम् विदुः पिण्डाकाशस्थलम् विदुः घटोपाधिर्यथाकाशः घटोपाधिर्यथाकाशः परिपूर्ण स्वरु पतः परिपूर्णस्वरूपतः तथा पिण्डस्थितो ह्यात्मा तथा पिण्डस्थितो ह्यात्मा परिपूर्णः प्रकाशते परिपूर्णः प्रकाशते अन्तस्थितं पराकाशम् अन्तस्थितम् पराकाशम् शिवमद्वैतलक्षणम् शिवमद्वैतलक्षणम् भावयेद्यः सुमनसा भावयेद्यः सुमनसा पिण्डाकाशः स उच्यते पिण्डाकाशः स उच्यते शिवागारमिदम् प्रोक्तम् शिवागारमिदम् प्रोक्तम् शरीरम् बोधदीपितम् शरीरं बोधदीपितम् षट्त्रिंशतत्वघटितम् षट्त्रिंशतत्वघटितम् सुमनः पद्मपीठकम् सुमनः पद्मपीठकम् पराकाशस्वरूपेण पराकाशस्वरूपेण प्रकाशः परमेश्वरः प्रकाशः परमेश्वरः हृदाकाशगुहालीनो हृदाकाशगुहालीनो दृश्यते नः शरीरिणा दृश्यते नः शरीरिणा एतच्छिवपुरम् प्रोक्तम् एतच्चिव पुरम् प्रोक्तम् सप्त धातु समावृतम् सप्त धातु समावृतम् अत्र हृत् पङ्कजं अत्र हृत् पङ्कजं वेष्म सूक्ष्माम्बरमनोहरम् तत् तत्र साक्षात् तत्र सन्निहितम् साक्षात् सच्चिदानन्दलक्षणं सच्चिदानन्दलक्षणं नित्यसिद्धः प्रकाशात्मा नित्यसिद्धः प्रकाशात्मा जलस्थाकाशवच्छिवः जलस्थाकाशवच्छिवः जलस्थाश वाच्छिवः अन्तराकाश बिम्बस्थम् अशेषोपाधिवर्जितम् घटाकाश इव चिन्नम् घटाकाश इव चिन्नं घटा भावये चिन्मयं शिवम् भावयेचिन्मयं शिवम् इति पिण्डाकाशस्थलम्